नमस्कारः। ईपीजी पाठशालायां षोडशे पत्रे चतुर्थे पाठ्यांशे भवतः स्वागतम्। गत तृतीये पाठे भवता वास्तुनिर्माणे आधारभूतानाम् आयादि नवपदार्थानां निर्धारणं, शालायाः निर्माणे कालदिङ्निर्धारणम् एवं ध्रुवाद्येकशाला भवनानां तदवयवानां च स्वरूपम् अधीतम्। अस्मिन् चतुर्थे पाठे द्विशाल, त्रिशाल, चतुश्शाल भवनानां भेदैः सह प्रासादवास्तोः स्वरूपम् अथ च द्वारविन्यास वेदांश्च अध्येष्यते। यस्मिन् गृहे द्वे शाले स्तः तद्द्विशालं, यस्मिन् त्रीणि आलयानि तत्त्रिशालं, यस्मिन् चतस्रः शालाः तत् चतुश्शालमिति उच्यते। तत्र द्विशालानामपि पूर्वादिदिग्वशात् ध्रुवाद्येकशालावशाच्च त्रयोदश भेदाः वात, सिद्धार्थ, यमसूर्यप्रभृतयः भवन्ति। त्रिशालानामपि रिक्तदिशमाश्रित्य हिरण्यनाभ, पक्षघ्न, चुल्ली प्रभृति चत्वारः भेदाः एवं चतुश्शालानां द्वार आलिन्दयोः संख्यास्थितिवशात् सर्वतोभद्र, वर्धमान, रुचकेति पञ्चभेदाः जायन्ते। एतेषां विशदतया अत्र अस्मिन् पाठे अध्ययनमस्माभिः करिष्यते। एतदतिरिच्य अङ्गुल, हस्त, दण्ड, क्रोशादीनां मानानि अपि अस्माभिः पठ्यन्ते। वस्तुतः गृहवास्तुमतिरिच्य यः अपरः मुख्यवास्तुभेदः असौ प्रासादवास्तुरिति उच्यते। इदं प्रासादवास्तु अपि राजप्रासाद, देवप्रासाद इति भेदाभ्यां द्विधा। तत्र आदौ देवप्रासादानां तदवयवानां च गर्भगृह, लिङ्ग, पीठिका, जगति, प्रदक्षिणा, शिखराणां मानानि पठ्यन्ते। ततः राजप्रासादानां षोडशविधानां मेरु, मन्दर, कैलास प्रभृतीनां स्वरूपं, लक्षणानि च अभिधीयन्ते। एतदतिरिच्य गृहे प्रासादे वा कश्चन महत्त्वपूर्णः अवयवः भवति द्वारमिति। तस्य द्वारस्य कदा कस्यां दिशि विन्यासः स्यात् अथ च कथं तस्य वेधः भवति इति एतत् सर्वमपि अस्मिन् विचार्यते। अतः अयं पाठः अतिमहत्त्वाधायी वर्तते। त्रयोदशविधानां द्विशालभवनानां स्वरूपम्। द्विशालवास्तु अर्थात् यस्मिन् वास्तुनि गृहे वा द्वे शाले स्तः। ग्रन्थेऽस्मिन् द्वयोः दिशोः शालास्थापनक्रमेण मुख्यतया षड्विधानि द्विशालगृहाणि उक्तानि। तेषामेव आकृत्यादिवशात् शालाविशेषस्य निर्माणात् त्रयोदशभेदाः सञ्जायन्ते। तद्यथा द्विशालानां तद्गृहाणां भेदाश्चैव त्रयोदश फलपाकार्थमेतेषां मया प्रोक्तं सुविस्तरात्। कथमेतेषु गृहेषु शालयोः स्थितिः स्यात् इति जिज्ञासायाम् उच्यते यत् तयोः दिग्वशात् स्थितिः निरूप्यते। कथमेतेषु गृहेषु शालयोः स्थितिः स्यात् इति जिज्ञासायां तयोः दिग्वशात् स्थितिं निरूपयति विश्वकर्मा। पूर्वयाम्यपश्चिमं पश्चिमोत्तरमथोत्तरपूर्वकं प्राक्प्रतीचिमथ दक्षिणोत्तरं वास्तु षड्विधमिदं द्विशालकम्। अर्थात् पूर्वदक्षिणयोः, दक्षिणपश्चिमयोः, पश्चिम उत्तरयोः, उत्तरपूर्वयोः, पूर्वपश्चिमयोः एवं उत्तरदक्षिणयोः दिशोः शालास्थितिवशात् एतानि द्विशालगृहाणि प्रधानतया षड्विधानि वर्तन्ते। पुनरेतेषां प्रभेदाः गतपाठोक्तध्रुवादिशालाविशेषस्य तत्तद्दिशि निर्माणात् जायन्ते। द्विशालगृहाणां त्रयोदशप्रभेदाः विश्वकर्मप्रकाशे एवं उल्लिखिताः सन्ति। वातं, सिद्धार्थं, यमसूर्यं, दण्डं, काचं, चुल्ली, शोभनं, कुम्भं, नन्दं, शङ्खं, सम्पुटं, कान्तं प्रथमं, कान्तं द्वितीयमिति। सम्प्रति एकैकस्य द्विशालगृहस्य संक्षिप्ततया स्वरूपं फलञ्च अत्र उपस्थाप्यते। वातं, यस्य दक्षिणे दुर्मुखसंज्ञिकाशाला एवं पश्चिमे खरसंज्ञिकाशाला भवेत् तत् वातं द्विशालगृहं भवति। इदं वातरोगप्रदं भवति। अर्थात् गृहेऽस्मिन् वासात् गृहस्वामी तत्सम्बन्धिनश्च वातरोगेण पीडिताः भवेयुः। सिद्धार्थं,
यस्य दक्षिणे दुर्मुखसंज्ञिकाशाला एवं पश्चिमे धान्यशाला स्यात् तत् सिद्धार्थसंज्ञकं द्विशालगृहं भवति। इदं सर्वसिद्धिदं भवति। अर्थात् गृहेऽस्मिन् वासात् गृहस्वामी तत्सम्बन्धिनश्च सर्वविधसुखान् अवाप्नुयुः। यमसूर्यं पश्चिमे धान्यसंज्ञकशाला उत्तरे च जयनाम्नी शाला यदि स्यात् तर्हि तत् द्विशालगृहं यमसूर्यमित्युच्यते। इदं मृत्युदं ज्ञेयम्। अर्थात् गृहेऽस्मिन् वासात् गृहस्वामी तत्सम्बन्धिनश्च मृत्युं प्राप्नुयुः अथवा मृत्युतुल्यकष्टेन पीडिताः भवेयुः। दण्डं पूर्वे खरनाम्नी शाला उत्तरे धान्य इत्याख्या शाला यस्मिन् गृहे भवेत् तद्विशालगृहं दण्डम् इति उच्यते। यस्मिन् वासात् गृहस्वामी वारं वारं दण्डभाग् भवति। काचं दुर्मुखशाला दक्षिणे एवं जयशाला उत्तरे यत्र स्यात् तत् काच्यसंज्ञकं द्विशालगृहं कथ्यते। एतादृशं गृहं बन्धुनाशं धनक्षयं च करोति। चुल्ली यदि पूर्वे खरशाला एवं पश्चिमे धान्य संज्ञकशाला भवेत् तर्हि तद्विशालं गृहं चुल्ली इत्युच्यते। अत्र वासात् गृहस्वामिनः तत्सम्बन्धिनां वा धनधान्ये अथवा पशूनाम् उत वाहनानां संख्यायां वृद्धिर्भवति। शोभनं यदि दक्षिणे विपक्षसंज्ञकं पश्चिमे च क्रूरसंज्ञकम् आलयं स्यातां तर्हि तत् द्विशालगृहं शोभनमिति उच्यते यत् अतिधनधान्यप्रदं भवति। कुम्भं यदि दक्षिणपश्चिमयोः विजयसंज्ञके शाले भवेतां तर्हि तत् कुम्भं द्विशालगृहमुच्यते यत् स्त्रीपुत्रादिभिः समृद्धिं जनयति। नन्दं यदि धनसंज्ञककक्षः पूर्वे एवं धान्यः कक्षः पश्चिमे स्यात् तर्हि एतद्विशालगृहं नन्दमिति अभिधीयते। इदं धनदायकं शोभादायकं च भवति। शङ्खं कयोश्चिदपि द्वयोः दिशोः यदि विजयसंज्ञकौ कक्षौ भवेतां तर्हि तत् शङ्खम् इति उच्यते। शङ्खवास्तु गृहस्वामिने शुभफलप्रदं भवति। सम्पुटं कयोश्चिदपि द्वयोः दिशोः यदि विपुलसंज्ञके शाले स्यातां तर्हि तद्विशालवास्तु सम्पुटम् इति नाम्ना व्यवह्रियते। इदं वास्तु धनधान्यादिसमृद्धिं जनयति। कान्तं कान्तस्य द्वौ भेदौ भवतः। यदि कयोश्चिदपि द्वयोः दिशोः सुवक्त्रसंज्ञकौ कक्षौ वर्तेते तर्हि तत् कान्तं प्रथमम् इति उच्यते। एवं यदि उभयोः दिशोः मनोरमसंज्ञकौ कक्षौ स्यातां तर्हि तत् कान्तं द्वितीयम् इति उद्गीर्यते। द्विविधमपि कान्तवास्तु शोभादायकौ भवेतां। त्रिशालवास्तूनां भेदाः। त्रिशालवास्तु तद्भवति यस्मिन् तिस्रश्शालाः भवेयुः। एताः तिस्रश्शालाः तिसृषु दिक्षु निर्मिताः भवन्ति। अर्थात् एकस्यां दिशि भूखण्डं रिक्तं भवति। रिक्तदिशमाश्रित्य एव त्रिशालवास्तूनां चत्वारो मुख्यभेदाः क्रमशः हिरण्यनाभं, सुक्षेत्रं, चुल्ली, पक्षघ्नम् इति भवन्ति। तेषां स्वरूपं फलं च ग्रन्थेऽस्मिन् सम्यक्तया निरूप्यते यदेकैकशः अत्र उपस्थाप्यते। हिरण्यनाभं यस्मिन् वास्तुनि उत्तरदिशि गृहं द्वारं वा न स्यात् अर्थात् तत्र निर्माणाभावे रिक्तता भवेत् तत् त्रिशालवास्तु हिरण्यनाभम् इति उच्यते। एतादृग्गृहं राज्ञां सुखं वर्धयति। अनेन इदमपि सूच्यते यदिदं त्रिशालवास्तु राजाद्यधिकारिभ्यः निर्मेयः। सुक्षेत्रं यस्मिन् वास्तुनि पूर्वदिशि शाला द्वारं वा न भवेत् तद् वास्तु सुक्षेत्रमिति उच्यते। अतः अस्मिन् त्रिशालवास्तुनि उत्तर दक्षिण पश्चिमदिक्षु कक्षानां निर्माणं क्रियते। इदं सुक्षेत्रसंज्ञकं त्रिशालगृहं पुत्रपौत्राणां वृद्धिदम् एवं धनधान्यसमृद्धिदं भवति। अर्थात् अस्मिन् गेहे निवासात् गृहस्वामिनः पुत्रपौत्रादयः एधन्ते धनधान्यादिभिः सम्पन्नता च जायते। यद्यपि इदमपि गृहं शुभप्रदम् उक्तं तथापि हिरण्यनाभवत् अधिकारिभ्यः निवासाय इदं न निर्दिष्टम्। अनेन इदं सामान्यजनेभ्यः अर्थात् उच्चमध्यमवर्गेभ्यः निवासाय सङ्केतित इति वक्तुं शक्यते। चुल्ली यस्मिन् त्रिशालगृहे याम्यदिक् अर्थात् दक्षिणदिशा शालाविहीना स्यात् तत् त्रिशालगृहं चुल्लिसंज्ञकं भवति। गृहेऽस्मिन् पूर्व उत्तर पश्चिमदिक्षु शालाः भवन्ति। दक्षिणदिशि रिक्तता वास्तुशास्त्रीयदृष्ट्या अप्रशस्तम् उद्गीर्यते। अतः अत्र निवासस्य अशुभफलमगादि विश्वकर्मणा। एतादृशि गृहे निवासात् पुत्रपौत्रादीनां नाशः धनस्यापि हानिः भवति।
पक्षघ्नम। यस्मिन् त्रिशालगृहे प्रत्यक् अर्थात पश्चिम दिशि शाला न भवेत् तत् पक्षघ्नम इति कथ्यते। अर्थात गृहेस्मिन् उत्तर पूर्व दक्षिण दिक्षु शालाः भवन्ति। यथा दक्षिण दिशि रिक्ततायाः निषेधः वास्तुशास्त्रे प्रथितः तथैव पश्चिम दिशि अपि अवगन्तव्यः। एतादृशि गृहे निवासात् गृहस्वामी अशुभफलं भुङ्क्ते। इदं त्रिशालगृहं पुत्रपौत्रादीनां दोषदम अर्थात मनसि आचरणे वा दोषं यत् उत्पादयति। एतादृशं रिक्त पश्चिम दिक् पुरमपि न निर्मेयं यतो हि तत्पुरवासिषु चारित्रिक भ्रष्टतां जनयति। एते चत्वारो प्रमुखभेदाः त्रिशालवास्तूनां भणिताः। एतान् भेदान् आश्रित्य अस्यैव त्रिशालवास्तोः 14 उपभेदाः भवन्ति येषां वर्णनं वास्तुशास्त्रीयग्रन्थेषु विद्यते। चतुश्शालवास्तुभेदाः। चतुश्शालवास्तुनि चतसृषु दिक्षु शालाः कक्षाः वा भवन्ति। ग्रन्थेऽस्मिन् चतुश्शालगृहाणां 5 मुख्यभेदाः वर्णिताः वर्तन्ते। ते च क्रमशः सर्वतोभद्रं, नन्द्यावर्तं, वर्धमानं, स्वस्तिकं, रुचकम् इति। एते भेदाः अलिन्दस्य संख्यास्थित्यनुसारेण जायन्ते। एतेषां निर्माणं प्रायः पुरेषु नगरेषु वा उच्चमध्यमवर्गेभ्यः क्रियते। तेषां स्वरूपं फलं च ग्रन्थेऽस्मिन् एवं निगदितम् अस्ति। सर्वतोभद्रं। सर्वतोभद्रं निरूपयन् विश्वकर्मा कथयति यत् अलिन्दानां ह्यवच्छेदो नास्ति यत्र समन्ततः तद्वास्तु सर्वतोभद्रं चतुर्द्वारसमन्वितं नृपाणां विबुधानां च गृहं सौख्यप्रदायकम् इति। अर्थात् यस्मिन् गृहे अलिन्दानाम् अवच्छेदः अवकाशः आकाशः अन्तरं वा नास्ति अर्थात् समन्ततः चतसृषु दिक्षु अलिन्दानि स्युः तत् चतुर्द्वारसमन्वितं गृहं वास्तु सर्वतोभद्रम् इत्युच्यते। इदं गृहं नृपाणां विबुधानां च कृते सौख्यप्रदायकं भवति। नन्द्यावर्तं। यस्मिन् गृहे शालाभित्तिमारभ्य तया भित्त्या संलग्नं कृत्वा प्रदक्षिणक्रमेण सर्वाणि अलिन्दानि स्युस्तद्गृहं नन्द्यावर्तम् इत्याचक्षते। गृहेऽस्मिन् विनापरेण अर्थात अपरं पश्चिमदिशं हित्वा अन्यासु दिक्षु द्वाराणि भवन्ति। तथा हि प्रदक्षिणान्तकैः सर्वैः शालाभित्तिरलिन्दकैः विनापरेण द्वारेण नन्द्यावर्तम् इति स्मृतम्। नन्द्यावर्तस्य फलं प्रकटयन् ग्रन्थकारः ब्रूते यत् श्रेष्ठं सुतारोग्यकरं सर्वेषां शुद्धजन्मनाम् इति। वर्धमानं। यस्मिन् गृहे दक्षिणं द्वारं विहाय अन्य दिक्षु द्वाराणि स्युः एवं प्रधानभवनस्य द्वारं पुरतः यः अलिन्दः सः दक्षिणोत्तरभित्त्या संलग्नो भवेत् एवं अवशिष्टालिन्दाः प्रदक्षिणक्रमेण स्थिताः भवेयुः तर्हि तद्गृहं वर्धमानमिति उच्यते। इदं वर्धमानसंज्ञकं चतुश्शालगृहं सर्ववर्णानां ब्राह्मणादीनां कृते शुभदं वृद्धिदं पुत्रपौत्रप्रदञ्च भवति। स्वस्तिकम्। यस्मिन् वास्तुनि पश्चिमोत्तरतः पश्चिमदिशि स्थितः अलिन्दः उत्तरतः दक्षिणोत्तरभित्त्या शालया वा संलग्नः भवेत् तदुत्थितौ अर्थात् तस्याः पश्चिमदिशायाः उत्थितौ द्वौ अलिन्दौ प्रागन्तौ पूर्वदिशि स्थितशालायाः भित्त्या संलग्नौ भवेताम्। अन्यः चतुर्थोऽलिन्दः तन्मध्ये विधृतः अर्थात् तयोः पूर्वोक्तयोः अलिन्दयोः मध्ये स्थितो भवेत् तर्हि एतादृशं चतुश्शालगृहं स्वस्तिकं शुभफलदं भवति। रुचकम्। चतुश्शालभवनेषु अन्तिमं रुचकसंज्ञकं भवति। अस्य स्वरूपमेवं जगाद ग्रन्थकारः। प्राक्पश्चिमालिन्दौ याम्यन्तगौ तद्भवौ परौ सौम्यद्वारं विना तु स्यात् रुचकाख्यं तु तत्स्मृतम् इति। अर्थात यस्मिन् गृहे प्राक्पश्चिमालिन्दौ प्राग्दिशि स्थितोलिन्दः पश्चिमदिशि स्थितोलिन्दश्च याम्यन्तगौ अर्थात दक्षिणोत्तरभित्त्या संलग्नौ भवेताम् एवं परौ अर्थात अपरौ द्वौ अलिन्दौ तद्भवौ तयोः पूर्वापरालिन्दयोः मध्यं गतौ स्याताम्। अथ च गृहेऽस्मिन् यदि सौम्यद्वारम् उत्तरदिशि द्वारं न भवेत् तर्हि इदं रुचकाख्यं रुचकसंज्ञं चतुश्शालगृहं भवेत्। इदं सामान्यजनानां निवासाय शुभफलप्रदं भवति। हस्तादिप्रमाणानि। यद्यपि ग्रन्थेऽस्मिन् विस्तरेण परिमाणविषयः निरूपितः अस्ति किन्तु अत्र संक्षिप्ततया अयं विषयः उपस्थाप्यते। तत्रादौ अङ्गुलादिमानमेवं वर्णितमस्ति। 24 हस्तमानं प्रचक्षते चतुर्हस्तो भवेत् दण्डः क्रोशं तद्द्विसहस्रकम् इति। अर्थात् 24 अङ्गुलैः एकं हस्तः 4 हस्तैः दण्डः तेन दण्डमानेन द्विसहस्रकं अर्थात् 200 दण्डेन एकः क्रोशः भवति। 4 क्रोशैः योजनं 10 हस्तैः एकः वंशः 20 वंशैः एकं निवर्तनम् एवं 4 निवर्तनैः एकं क्षेत्रं बीघा इति हिन्द्यां
उच्यते। प्रासादवास्तुनः निर्माणस्य फलम्। एतावता ग्रन्थोक्तगृहवास्तूनां संक्षेपेण ज्ञानं भवता लब्धम्। ग्रन्थेऽस्मिन् प्रासादवास्तुनोऽपि वर्णनं विद्यते, यस्य संक्षिप्ततया अत्र उल्लेखः क्रियते। तत्र आदौ प्रासादनिर्माणस्य फलं निरूपयन् विश्वकर्मा वदति यत् यः भगवतः विष्णोः प्रासादं निर्मातुं यतते असौ आत्मना सह स्वकीयानि 8 कुलानि अपि तारयति। अग्रे प्रासादनिर्माणाय प्रयुक्तान् पदार्थान् आश्रित्य लभ्यमाणफलस्य कोटिम् अभिव्यञ्जयन् ग्रन्थकारः वक्ति यत् मृण्मयप्रासादस्य निर्माणात् यावत् फलं लभ्यते तद् 10 गुणितं भवति यदि शैलमयप्रासादस्य निर्माणं कारयेत्। ततोपि 10 गुणितं फलम् अधिकं भवति यदि लौहमयप्रासादस्य निर्माणं कार्यते। 100 गुणं फलं ताम्रमयप्रासादस्य निर्माणात्, 1000 गुणितं फलं रजतमयप्रासादनिर्माणात्, तस्मात् 1000 गुणितं फलं सुवर्णमयप्रासादस्य निर्माणात् भवति। प्रासादवास्तुनः विविधाङ्गानां मापनं। ग्रन्थकारमते प्रासादस्य निर्माणाय 64 वास्तुपदानां विन्यासः क्रियते। प्रासादस्य विविधाङ्गानि गर्भगृह, शिखर, प्रदक्षिणा प्रभृतीनि भवन्ति, येषां विविधमानानि ग्रन्थेऽस्मिन् निगदितानि सन्ति। तत् संक्षिप्ततया अत्र उपस्थाप्यते। आदौ देवालयनिर्माणयोग्या भूमिः 16 भागेषु विभजनीया। ततः मध्ये 4 षोडशांशेषु गर्भगृहस्य रचना कार्या। गर्भमण्डपस्य विस्तृतिः दैर्घ्यञ्च गर्भसूत्रैकेन समं स्यात्। गर्भपञ्चमांशेन तुल्यं प्राग्जीवस्य अर्थात् गर्भमण्डपद्वारस्य परिमाणं ज्ञेयम्। 4 षोडशांशानां यन्मानं तत्तुल्यप्रमितं भित्तीनाम् उच्छ्रितिः विधेया। द्विगुणोच्छ्रितिप्रमाणेन शिखराणाम् उच्छ्रायः निर्मेयः। उच्छ्रितेः अष्टमांशेन प्रासादस्य प्रदक्षिणा रचनीया। एतदतिरिच्य प्रासादस्य विशिष्य शिवमन्दिरस्य विविधावयवानाम् इतरप्रमाणानि अभिधीयन्ते ग्रन्थेऽस्मिन्। तदनुसारेण शिवलिङ्गप्रमाणेन समं पीठिकाप्रमाणं करणीयम्। पीठिकार्धप्रमाणेन शिवालयस्य भित्तेः विस्तृतिमानं स्थापनीयम्। भित्तेः उत्सेधमानेन द्विगुणितं शिखरस्य परिमाणं स्यात्। शिखरस्य निष्कांशेन प्राग्रीवा विधेया। शिखरस्य चतुर्थांशमानेन मन्दिरस्य प्रदक्षिणा आर्च्या। प्रदक्षिणमानेन तुल्यम् अग्रमण्डपस्य परिमाणं तथा तदर्धं मुखमण्डपं निर्मेयम्। तथा हि अथान्यत् सम्प्रवक्ष्यामि प्रासादं लिङ्गमानतः लिङ्गपूजा प्रमाणेन कर्तव्या पीठिका बुधैः। पीठिकार्धेन भागेन स्यात्तन्मानेन तु भित्तयः। बाह्यभित्तिप्रमाणेन उत्सेधस्तु भवेत् ततः। भित्त्युच्छ्रायात्तु द्विगुणः शिखरस्य समुच्छ्रयः। शिखरस्य चतुर्भागाः कर्तव्यास्य प्रदक्षिणाः। प्रदक्षिणायास्तु समस्त्वग्रतो मण्डपो भवेत्। तस्य चार्धेन कर्तव्यस्त्वग्रतो मुखमण्डपः इति। प्रासादान् निर्गतौ 2 कपोतौ गर्भमानेन समौ निर्मेयौ, ययोः उच्छ्रितिमानं भित्त्युच्छ्रायतुल्यं स्यात्। कपोतमञ्जर्याः अर्धप्रमाणेन शुकनासा एवं शुकनासायाः अर्धांशेन वेदीबन्धः रचनीयः। वेद्या उपरि यच्छेषं तत् आमलकसारम् इति नाम्ना भिधीयते। प्रासादस्य बाह्ये तत् तृतीयांशेन रथः निर्मेयः। मन्दिरस्य समन्ततः तच्चतुर्थांशेन रथनेमिः आर्चा। यत् पूर्वं शिखरमुक्तं तत् त्रिविधम् अवबोध्यम्। तानि 3 प्रकाराणि वर्तन्ते, ज्येष्ठं, मध्यमं, कनिष्ठम् इति। वस्तुतः शिवलिङ्गानुसारेण शिखरस्य प्रकारः निर्मेयः। यदि ज्येष्ठस्य शिवलिङ्गस्य निर्माणं क्रियते तर्हि तस्मिन् प्रासादे शिखरमपि ज्येष्ठं भवेत्। एवमेव अग्रेपि अवगन्तव्यम्। 16 लक्षणानि तत्फलञ्च। एतावता देवप्रासादानां विविधावयवानां परिमाणानि भवता अधीतानि। तदनु विश्वकर्मप्रकाशे 16 प्रकारकाः प्रासादाः राजप्रासादाः वा निरूपिताः विद्यन्ते। अत्रेदमवधेयं यत् यद्यप्येते राजप्रासादाः वर्तन्ते तथापि देवप्रासादानाम् अपि तथाविधनिर्माणं यथाशक्यं यथावश्यकतानुसारं कर्तुं शक्यते। ते राजप्रासादाः क्रमशः एवं सन्ति: मेरुः, मन्दरः, कैलासः, कुम्भः, गजः, मृगः, विमानच्छन्दकः, सर्वतोभद्रः, गरुडः, नन्दनः, नन्दिवर्धनः, सिंहः, वृषः, सुवर्णः, पद्मकः, समुद्रक इति। सम्प्रति एतेषाम् अत्र एकैकशः स्वरूपं प्रमाणञ्च प्रस्तूयते। मेरुप्रासादः
यस्मिन् शतशृङ्गाः तथा 4 द्वाराणि स्युः तादृशः 16 तलावच्छिन्नः नानाविचित्रशिखरः अनेकैः विविधाकृतिवद्भिः शिखरैः विन्यस्तः शोभमानः प्रासादः मेरु इति संज्ञया प्रथितोऽस्ति। तथा हि विश्वकर्मा प्रासादानामतः प्रोक्ता विभागं शृणुत द्विजाः शतशृङ्गश्चतुर्द्वारो भूमिका षोडशोच्छ्रितः नानाविचित्रशिखरो मेरुप्रासाद उच्यते इति। मन्दरकैलासप्रासादौ मन्दरप्रासादोऽपि मेरुवत् अनेकैः शृङ्गैः विचित्राकारैः शिखरैश्च युक्तो भवति, किन्तु अयं 12 तलैः भूमिकाभिः वा अन्वितो भवति। यद्यपि कैलाससंज्ञकः प्रासादः मेरुमन्दरयोर्वत् नानाशृङ्गशिखरसमन्वितो भवति, किन्तु अयं नवभूमिकः भवति, अर्थात् अस्मिन् नवभूमयः तलानि वा भवन्ति। विमानच्छन्दकनन्दिवर्धननन्दनप्रासादाः। विमानच्छन्दकः पूर्वोक्तप्रासादवत् अनेकशिखरान्वितः किन्तु 8 भूमिकः भवति। नन्दिवर्धनप्रासादः पूर्वोक्तमेरुमन्दरप्रभृतिप्रासादवत् नानाशिखरान्वितः किन्तु 7 भूमिकाः भवति। एवं यस्मिन् प्रासादे 20 संख्याकाः अण्डाकाराः शृङ्गाः स्युः असौ अथवा 20 शृङ्गैः युक्तः अण्डाकारः यः भवेत् सः नन्दनसंज्ञकः प्रासादः व्याचक्षते। सर्वतो भद्रः अयं प्रासादः नानारूपसमन्वितः नानाभिः अनेकैः रूपैः आकृतिशृङ्गशिखरादिभिः संयुक्तः सन् सर्वमङ्गलकारी भवति। अस्य वैशिष्ट्यमिदं यदयं विविधाकारो भवति। अयं चतुरस्रः अष्टास्रः षोडशास्रकसंयुक्तो अथवा वर्तुलाकारः भवति। षोडशास्रकसंयुक्तो नानारूपसमन्वितः अनेकशिखरस्तद्वत् सर्वतो भद्र उच्यते इति। वल्लभी छन्दकः चन्द्रशालया उपेतः एवं 5 भूमिकः यः प्रासादः सः वल्लभी छन्दकः इत्याख्यायते। तस्मिन् 3 शुकनासाः भवन्ति। अस्य उच्छ्रायः वृषसंज्ञकप्रासादेन समोपगन्तव्यः। अस्य मण्डलं विविधैः चित्रैः वर्जितः रहितः वा भवति। सिंहगजकुम्भप्रासादाः। सिंहाकृतियुतः सिंहप्रासादः, गजाकारः गजप्रासादः एवं कुम्भाकारः कुम्भप्रासादः इति। अयं गजप्रासादः 6 भूमिकाभिः युतः, कुम्भः 9 भूमिकाभिः एवं गजः अनेकचन्द्रशालान्वितः भवति। समुद्रकपद्मकमृगराजप्रासादाः। समुद्रकप्रासादः अङ्गुलिपुटेन समः भवति। 5 अण्डकैः समन्वितोऽयं षोडशाकारवान् भवति। अयं पद्मकः प्रासादस्तु भूमिद्वयेन समन्वितो भवति। अस्य पार्श्वयोः उत्तरदक्षिणयोः दिशोः एकैकं चन्द्राकारप्रकोष्ठं निर्मीयते। पद्मकमृगराजयोः अत्यन्तं साम्यं दृश्यते। उभावपि द्वितलान्वितौ षोडशकोणान्वितौ च भवेताम्। तयोः मध्ये अन्तरद्वयं वर्तते। पद्मकस्तु द्वयोः दिशोः चन्द्रशालया अन्वितो भवति, किन्तु मृगराजः केवलम् एकस्यां दिशि चन्द्रशालया समन्वितो भवति। अथ च द्वितीयमन्तरमिदमस्ति यत् मृगराजः विचित्रैः शिखरैः सुशोभितो भवति, किन्तु पद्मकस्तथा न भवति। गरुडप्रासादः। गरुडप्रासादस्य 2 भेदौ स्तः। प्रथमे भेदे 3 चन्द्रशालाः भवन्ति। अयं पर्यङ्काकारः 7 भूमिकः भवति। अपरः यः गरुडस्य भेदः तस्मिन् 86 संख्याकाः शालाः 10 भूमिषु तलेषु वा स्थिताः प्रत्यक्षीक्रियन्ते। वृषप्रासादः। अस्मिन् प्रासादे 5 अण्डाकाराणि प्रकोष्ठानि भवन्ति। अयं 3भूमिकः हस्तचतुष्टयात्मकगृहयुक्तः भवति। प्रासादानां तद् अवयवानां च परिमाणानि। उपरि वर्णितानां प्रासादानां परिमाणं निगदयन् विश्वकर्मा वदत् यत् मेरुः 50 हस्तः भवति। मन्दारस्तु मेरुरपेक्षया 5 हीनकः अर्थात् 45 हस्तयुतः। कैलासः 40 हस्तप्रमितः। नन्दिवर्धनकः 32 हस्तान्वितः। नन्दनः 30 हस्तप्रमितः। सर्वतोभद्रः 16 हस्तप्रमितः भवति। एवं क्रमेण अग्रेपि अवगन्तव्यः। प्रासादलक्षणात् परं देवप्रासादस्य लिङ्ग, पीठिका, कण्ठ, पद, पट्टिका, जगति प्रणालादीनाम् अवयवानां परिमाणानि विशदतया वर्णितानि सन्ति। तदनुसारेण लिङ्गस्य अर्थात् शिव विष्णु दुर्गा प्रभृतिमूर्तेः यावन्मितम् अङ्गुलात्मकं मानं भवेत् तत् तृतीयांशेन पीठिकायाः रचनाकार्याः। पीठिकायाः अर्थात् मूर्तेः अधिष्ठानस्य यदुच्छ्रायः निर्मेयः तस्य 16 भागाः कल्पनीयाः। तथा एकः षोडशांशतुल्यः भागः भूमौ प्रवेशनीयः। ततश्चतुर्भिः षोडशांशैः जगति निर्मेया। तदनु एकं षोडशांशं वृत्तसंज्ञं 3 क्रमशः कण्ठ पद पट्टिकाः रचनीयाः। पीठिकायाः अङ्गुलात्मकं मानं त्रिगुणितं कृत्वा तन्मानस्य एकांशेन प्रणालस्य निर्माणं विधेयम्। एवं क्रमेण अन्येषाम् अवयवानां प्रमाणानि विस्तरेण निरूपितानि सन्ति। तत्तत्रैव द्रष्टव्यम्। द्वारविचारः।
पाठान्ते ग्रन्थोक्तद्वारस्थापनादिविषयाः संक्षेपेण उपस्थाप्यन्ते। तत्र आदौ द्वारस्थापनदिक्कालविचारः, द्वारशुद्धिः, द्वारवेधादिविषयाः विस्तरेण निरूपिताः विद्यन्ते, येषामत्र संक्षिप्ततया परिचयात्मकस्वरूपं प्रस्तूयते। द्वारविन्यासाय दिग्विचारः। द्वारविन्यासे बहूनि मतानि अथवा बहवः पक्षाः ग्रन्थेऽस्मिन् प्रतिपादिताः वर्तन्ते। सर्वादौ तु इदमुच्यते यत् यस्यां दिशि वास्तुनरस्य मुखमस्ति तस्यां दिशि गृहस्यापि मुखं द्वारं वा विन्यसनीयम्। ततः सूर्यसंक्रमितराशिवशात् विविधदिक्षु द्वारस्थापनाय विविधमतानि उपलभ्यन्ते। एकस्मिन् मते कन्यादित्रिषु राशिषु पूर्वादिदिक्क्रमेण द्वारस्थापनं न विधेयम्। अर्थात् कन्या तुला वृश्चिक राशिषु सूर्यस्य स्थितिवशात् पूर्वदिशि, धनु मकर कुंभ राशिषु अन्यतमे स्थिते रवौ दक्षिणदिशि, मीन मेष वृष राशिषु अन्यतमे रवौ पश्चिमदिशि एवं कर्क कुंभयोः सूर्यस्य स्थितिवशात् पूर्व, मीन मेष वृष राशिषु अन्यतमे रवौ पश्चिमदिशि द्वारं न करणीयम्। अन्यमतानुसारेण कर्ककुंभयोः सूर्यस्य स्थितिवशात् द्वारं पूर्व-पश्चिमदिशोः विन्यसनीयम् एवं मेषवृश्चिकयोः स्थिते रवौ उत्तरे दक्षिणे च द्वारं स्थापनीयम्। एतदतिरिच्य अन्यान्यपि मतानि सन्ति यानि भ्रमं जनयन्ति, अतः अत्र न प्रस्तूयन्ते। अग्रे राशीनां ब्राह्मणादिवर्गमाश्रित्य द्वारस्थापनाय दिङ्निरूपणं क्रियते। कर्क वृश्चिक मीन राशिभ्यः ब्राह्मणवर्णेभ्यः पश्चिमदिशि, क्षत्रियवर्णेभ्यः मेष सिंह धनु राशिभ्यः उत्तरदिशि, वैश्यवर्णेभ्यः वृष मकर कन्या राशिभ्यः पूर्वदिशि एवं मिथुन तुला कुंभ राशिभ्यः दक्षिणदिशि द्वारं स्थापनीयम्। गोचरवशात् चन्द्रस्य राशिषु सञ्चरणात् विविध दिशि द्वारस्थापनकालं सूचयन् ग्रन्थकारः वक्ति यत् मेष सिंह धनु राशिषु अन्यतमे गते चन्द्रे पूर्वदिशि, वृष कन्या मकर राशिषु गते चन्द्रे दक्षिणे, मिथुन तुला कुंभ राशिषु अन्यतमे स्थिते शशिनि पश्चिमे एवं कर्क वृश्चिक मीन राशिषु अन्यतमे चन्द्रे उत्तरदिशि द्वारस्य स्थापना विधेया। एतदतिरिच्य नक्षत्रवशात् द्वारस्थापनाय दिङ्निर्धारणं कृतं वर्तते विश्वकर्मणा। यथा कृत्तिका, रोहिणी, मृगशिरा, आर्द्रा, पुनर्वसु, पुष्य, आश्लेषा एतानि नक्षत्राणि पूर्वदिशः स्वामिनः भवन्ति। मघा, पूर्वा फाल्गुनी, उत्तरा फाल्गुनी, हस्त, चित्रा, स्वाति, विशाखा एतानि दक्षिणदिशः स्वामिनः। अनुराधा, ज्येष्ठा, मूल, पूषा, उषा, अभिजित, श्रवण एतानि सप्त पश्चिमस्य एवं धनिष्ठा, शतभिषा, पूर्वा भाद्रपद, उत्तरा भाद्रपद, रेवती, अश्विनी, भरणी एतानि सप्त उत्तरदिशः स्वामिनः विद्यन्ते। अत्रेदम् अवधेयं यत् यस्यां दिशि द्वारं विन्यसनीयं तस्यां दिशि स्थिते नक्षत्रे यदा चन्द्रः आगच्छेत् तदा द्वारं स्थापनीयम्। यस्यां दिशि द्वारनिर्माणं विधेयं तस्यां यानि नक्षत्राणि उक्तानि तेभ्यः पृष्ठस्थनक्षत्रेषु, वामनक्षत्रेषु एवं दक्षिणनक्षत्रेषु यानि नक्षत्राणि भवेयुः तेषु अन्यतमे यदि चन्द्रो भवेत् तर्हि द्वारं न विन्यसनीयम्। वारमाश्रित्यापि द्वारस्थापनम् उक्तम्। तदनुसारेण रविवासरे नैऋत्ये, सोमवासरे उत्तरे, मंगलवासरे आग्नेये, बुधवासरे पश्चिमे, गुरुवासरे ईशाने, शुक्रवासरे दक्षिणे एवं शनिवासरे वायव्ये राहुमुखं ज्ञेयम्। अतः तत्तद्वारेषु तत्तद्दिशु द्वारं न स्थापनीयम्। वास्तुपदचक्रे द्वारस्थापनस्य फलम्। वास्तुपदचक्रेषु अन्यतमे पदे द्वारस्थापनस्य यत् फलं तदपि ग्रन्थेऽस्मिन् विस्तरेण प्रतिपादितं वर्तते, यदत्र संक्षेपेण उपस्थाप्यते। वास्तुपदचक्रे पदविशेषे द्वारस्थापनस्य शुभफलमुच्यते। जयन्ते वास्तुपदे द्वारस्थापनात् धनवृद्धिः, इन्द्रे द्वारं नृपवात्सल्यं करोति, पुष्पदन्ते निर्मितं द्वारं वृद्धिकारकं भवति, मुख्ये पदे धनपुत्रान् जनयति, आदित्ये वास्तुपदे द्वारात् धनसञ्चयः भवति। सम्प्रति अशुभफलं कथ्यते। यत्र अग्निपदं स्यात् तत्र द्वारस्थापनात् अग्निभयं, पर्जन्ये द्वारनिर्माणात् कन्यासन्ततिः अधिका जायते। सूर्यपदे द्वारात् क्रोधः उत्पद्यते, सत्ये द्वारस्थापनात् अनृतत्वं व्याप्नुयात्, भृशे द्वारात् क्रूरता, अंतरिक्षे चोरभयं, वितथे द्वारात् नीचत्वम् उत्पद्यते। भृंगराजपदे द्वारात् निर्धनता, मृगे पुत्रनाशः, पित्रे अल्पायुः, निर्धनता महद्भयञ्च भवेत्, सुग्रीवे पुत्रनाशः, असुरे नृपभङ्गश्च जायते। द्वारसम्बन्धी वेदस्य विषयोऽपि अतिविस्तरात् निरूपितोऽस्ति, यदत्र संक्षेपेण निरूप्यते। प्रधानद्वारस्य वेदः रथ्यया अथवा मार्गेण न भवितव्यः, यतोहि अनेन मार्गवेदेन ऐश्वर्यं बाधते, शोकञ्च जायते। प्रधानद्वारं पुरतः तत्समीपे वा यदि वृक्षः स्यात् तर्हि अयं तरुवेद इत्युच्यते। तरुवेदेन पीडिते गृहे वासात् बालानां मृत्युः भवति, विशिष्य अपस्माररोगम् उत्पद्यते। गृहस्य प्रधानद्वारं पुरतः जलस्रावोऽपि वेदः एव, यत् अनर्थं जनयति। गृहस्य प्रधानद्वारं
पुरतः विष्णुमन्दिरात् गृहे बालकाः पीडिताः भवन्ति। अन्येषां देवानां मन्दिरेण उत्पन्नः वेदः विनाशकारकः भवति। गृहमध्ये द्वारवेधात् धनधान्यनाशः भवति। अकारणमेव कलहः शोकश्च उत्पद्यते। नार्यः चरित्रभ्रष्टाः भवन्ति इति। यस्मिन् गृहे द्वे शाले स्तः तद्विशालमिति। तस्य द्वयोः दिशोः शालास्थापनक्रमेण आदौ 6 भेदाः ततः प्रकारान्तरेण 13 भेदाः भवन्ति। रिक्तदिशम् एव आश्रित्य त्रिशालवास्तूनां 4 मुख्यभेदाः हिरण्यनाभं, सुक्षेत्रं, पक्षघ्नं, चुल्ली इति भवन्ति। द्वारालिन्दयोः संख्यास्थितिभेदात् चतुश्शालवास्तूनां 5 मुख्यभेदाः भवन्ति। ते क्रमशः सर्वतोभद्रं, वर्धमानं, नन्द्यावर्तं, स्वस्तिकं, रुचकम् इति भवन्ति। 24 हस्तः, हस्तचतुष्टयात् दण्डः, दण्डद्विसहस्रेण एकः क्रोशः भवति। गृहवास्तोरनन्तरं प्रासादवास्तोः स्वरूपं निगदयन् विश्वकर्मा अवादीत् यत् यः मन्दिरस्य विशिष्य विष्णोः मन्दिरस्य निर्माणं कारयति सः आत्मना सह स्वकीयान् 8 कुलानि तारयति। प्रासादाः मेरु, मन्दर, कैलास, गज, कुम्भ, वृष, वल्लभीच्छन्दक प्रभृतिभेदैः 16 विधाः भवन्ति। तत्र मेरुः 50 हस्तमितः, मन्दरः 45 हस्तप्रमितः, कैलासः 40 हस्तमितः। एवं क्रमेण अन्येषामपि प्रासादानां प्रमाणम् अस्माभिः ज्ञातं। प्रासादानां ज्ञानात् परं द्वारस्य विन्यासः अस्माभिः ज्ञातः। कस्यां दिशि द्वारं विधेयम् इति निरूपयन् विश्वकर्मा अवदत् यत् मेष, सिंह, धनुराशिषु अन्यतमे गते चन्द्रे पूर्वदिशि, वृष, कन्या, मकरराशिषु अन्यतमे गते चन्द्रे दक्षिणदिशि, मिथुन, तुला, कुम्भराशिषु अन्यतमे गते चन्द्रे पश्चिमदिशि एवं कर्क, वृश्चिक, मीनराशिषु अन्यतमे गते चन्द्रे उत्तरदिशि द्वारं स्थापनीयम्। यस्यां दिशि द्वारं विन्यसनीयं ततः वाम, दक्षिण एवं पृष्ठे यानि नक्षत्राणि तेषु नक्षत्रेषु अन्यतमे चन्द्रस्य स्थितिः न भवेत् इति विशिष्टतया अस्माभिः अवधानं देयम्। एवमेव रविवारादिषु राहोः मुखं ज्ञात्वा द्वारस्य विन्यासः विधेयः। यस्यां दिशि यस्मिन् वारे राहोः मुखं स्यात् तस्यां दिशि तद्दिने द्वारं न विधेयम् इति शं धन्यवादः।